శ్రీ సూక్తంతో కుంకుమ పూజ. శ్రీ సూక్తం వినండి. మహావహ తాం మహావహ జాతవేదో లక్ష్మీమనుపగామినీ యస్యాం హిరణ్యం విందేయం గామశ్వం పురుషానః అశ్వపూర్వామృతమద్యామస్తినాథ ప్రబోధిని శ్రియం దేవీముపక్వయే శ్రీర్మాదేవీ జుషదా కాంసోస్మితామిరణ్యప్రాకారమార్ద్రాం జలం దీం తృప్తాం దర్పయందీం పద్మే స్థితాం పద్మవర్ణాం త్వామిహోపక్వయే శ్రియం చంద్రాం ప్రభాసామేషాజ్వలందీం శ్రియం లోకే దేవజుష్టాముదారా త్వాం పద్మినీమీం శరణమహం ప్రపద్యే అలక్ష్మీమేనశ్చదాం త్వాం వృణి ఆదిత్యవర్ణే తపసోది జాతో వనస్పతిస్తవ వృక్షోద బిల్వః తస్య ఫలాని తపసానుదంతు మాయాంతరాయాశ్చ బాహ్యా లక్ష్మీః ఉపైతమాం దేవసకః కీర్తిశ్చ మణినా సహ ప్రాదుర్భూతోऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुप्तिभासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यः अभोधिमसमर्दिं च सर्वानिर्णुत मे गृहातः गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्गरीशनीम् ईश्वरीं सर्वभूतानां त्वामिहोपक्वये श्रियं श्रीर्मे भजतो अलक्ष्मीर्मे नश्यतो मनसः काममाकोतिं वाचः सत्यमशीमहि पशोनागं रूपमन्यस्य मयि श्रीयतां विसः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लीतवसमे गृहे द्विजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यत्कर्णीं मिष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनुपगामिनी यस्यां हिरण्यं प्रभूतं गावो धास्योऽस्वान् विन्देयं पुरुषाणः यस्य चिप्रयतो भूत्वा जुहुयादाज्यमन्वः श्रियः पञ्चदशश्चञ्च श्रीकामशरदं जपेतोः आनन्दकर्दमश्चैव चिक्लित इति विश्रुताः ऋषयस्ते त्रयः पुत्राः स्वयं श्रीदेवी देवता पद्मासने पद्मऊरो पद्माक्षे पद्मसम्भवे त्वं माम्बे स्वपद्माक्षेण सौख्यं लभाम्यहम् अश्वदायि च गोदायि धनदायि महाधने धनं मे शदां देवी सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यमस्तैश्वाजा विगोरदं प्रजानां भवसि माता आयुष्मन्तं करोतु मां चन्द्राभां लक्ष्मीमीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसः धनमिन्द्रो बृहस्पतिर्वरुणं धनमष्टुदेः वैनतेय सोमं पिबतु रुद्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनि न क्रोधो न तमात्सर्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसोक्तं जपेत् सदा वर्षन्तु ते विभावरिदिवोऽभ्रस्य विद्युतः रोहन्त सर्वबीजानि न्यपब्रह्मद्विषोजिः ॐ पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व या सा पद्मासनस्था विपुलकटितटी पद्मवक्त्रायदाक्षि गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्तोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणकचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसति गृहे सर्वमाङ्गल्ययुक्ताः लक्ष्मीं क्षीरसमुद्रराजतनया श्रीरङ्गदामेश्वरी दासीभूतसमस्तदेव वनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीं सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्न मम सर्वदा वराङ्कुशोपासमभीतिमुद्रां करैर्वहं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्भां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बिके देवी नारायणि नमोऽस्तुते शरणागतदीनार्थपरित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते नमो देव्यै महादेव्यै शिवायै सततं नमः
नमः प्रकृत्यै भद्रायै नियतायै प्रणदास्पदा जगदम्बिकायै नमः महालक्ष्मी अष्टलक्ष्मी देवतायै नमः दिव्य परिमल कुंकुमार्चनं समर्पयामि చెప్పండి माता महालक्ष्मी अष्टलक्ष्मी देवतायै नमो नमः दिव्य परिमल कुंकुम अर्चन पूजां समर्पयामि नमस्करोमि बोल जगदम्ब महाराज्ञी की महालक्ष्मी माता की కుంకుమ సమర్పించండి అందరూ కూడా